మంగళమాంగళ్యేసివే సర్వార్ సదాద్వికేశరణేత్రయం భికేదేవి భద్రకాళీ నమోస్తుతే ఓం సి భద్రకాళీయే నమః అనది కాలము నుండి మానవులు తమ జీవితంలో విజయ సంతోషం సంతృప్తి బలం శాంతి దీర్ఘాయు మరియు శ్రేయస్సును సాధించడానికి శ్రీ భద్రకాళి మాత యొక్క ఆశీర్వాదం కోసం ఎదురు చూస్తుంటారు వాస్తవానికి జీవితంలో అన్ని విజయాలు మరియు సంతోషాలను సాధించడానికి మహాభద్రకాళి అష్టోత్తరం ఉత్తమ మార్గాలను చూపుతుంది అత్యంత శక్తివంతమైన మహాభద్రకాళి మంత్రాలను మరియు దాని యొక్క అసంఖ్యాక ప్రయోజనాలను మీరు ఈ మంత్రాలచే తెలుసుకునగలరు మన కళలు మరియు కోరికలను సాకారం చేసుకునేందుకు మనం ఎల్లప్పుడూ ఈ భద్రకాళి అష్టోత్తరాన్ని చదివి దేవుణ్ణి ఆ మాతను సంతోషపెట్టి మన ओरिकलो नरवेयलयला प्रयत्निस्ताम ॐ श्री भद्रकाळ्ये नमः श्री भद्रकाळी अष्टोत्रम् ॐ महेश्वर्यै नमः ओ देवी नमः ॐ जयन्त्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ल्याय नमः ॐ भगवत्यै नमः ॐ वन्ध्याय नमः ॐ भवान्ये नमः ॐ पापनाशिन्ये नमः ॐ चण्डिकायै नमः ॐ कालरात्र्यै नमः ॐ भद्रकाल्ये नमः ॐ अपराजिताये नमः ॐ महाविद्याये नमः ॐ महामायाये नमः ॐ महाबलाये नमः ॐ कात्यायन्ये नमः ॐ जयाये नमः ॐ दुर्गायै नमः ॐ मन्दारवनवासिन्यै नमः ॐ आर्याय नमः ॐ गिरिसु ये नमः ॐ दान्त्ये नमः ॐ महिषासुरौतिन्ये नमः ॐ सिद्धिधाय नमः ॐ बुद्धिधाय नमः ॐ नित्याय नमः ॐ वरदाय नमः ॐ वरवर्णिन्ये नमः ॐ अम्बिकाय नमः ॐ सुधाय नमः ॐ सौम्याये नमः ॐ जगन्मात्रे नमः ॐ शिवप्रियाये नमः ॐ भक्तसन्तापसंहार्धे नमः ॐ जगत्कर्त्रे नमः ॐ जगद्धात्रे नमः ॐ जगत्पालनतत्पराय नमः ॐ अव्यक्तायै नमः व्यक्तरूपाय नमः ॐ भीमाय नमः ॐ त्रिपुरसुन्दर्ये नमः ॐ अपर्णाय नमः ललिताये नमः ॐ विद्याये नमः ॐ पूर्णचन्द्रनिभनाय नमः ॐ चामुण्डाय नमः चतुराय नमः ॐ चन्द्राय नमः ॐ गुणोत्रविभागिन्य नमः ॐ भक्तवच्चलाय नमः ॐ सर्पशक्तिसमोक् य नमः ॐ हेरं भजनन्ये नमः ॐ काल्यै नमः ॐ त्रिगुणाय नमः ॐ यशोधराय नमः ॐ गुमाय नमः ॐ कलशहस्ताये नमः ॐ दैत्यदर्पणिकाधिन्ये नमः ॐ बुद्धे नमः ॐ कान्त्यै नमः ॐ क्षमायै नमः ॐ शान्त्ये नमः ॐ पोष्ट्ये नमः ॐ तुष्यै नमः ॐ धृत्यै नमः ॐ मत्यै नमः ॐ वरायुधराय नमः ॐ धीरायै नमः ॐ गौर्यै नमः ॐ शाङ्कर्ये नमः ॐ शिवाय नमः ॐ अष्टसिद्धिप्रधाय नमः ॐ शिवामाङ्गवासिन्य नमः य नमः ॐ ॐ श्रीदाय नमः ॐ कामदाय नमः ॐ मोक्षदाय नमः ॐ अपराय नमः ॐ चित्त्यस्वरूपाय नमः ॐ चिदानन्दाय नमः ॐ जयश्रीयै नमः ॐ जयदायिन्य नमः ॐ सर्वमङ्गलमाङ्गल्ये नमः ॐ जगत्त्रयाहितञ्च्यैन्यै नमः ॐ शर्वाण्यै नमः ॐ पार्वत्यै नमः ्याय नमः ॐ स्कन्दमात्रे नमः ॐ अखिलेश्वर्यै नमः ॐ प्रसन्नार्तिहराय नमः ॐ देव्यै नमः ॐ सुबगायै नमः ॐ कामरूपिण्ये नमः ॐ निराकाराय नमः ॐ साकाराय नमः महाकालिकायै नमः ॐ सुरेश्वर्यै नमः ॐ शेर्वायै नमः ॐ श्रद्धायै नमः ॐ ध्रुवाय नमः ॐ कृत्याय नमः ॐ मृडाणि नमः ॐ शरण्याय नमः ॐ सत्यं त्यकामदायै नमः इति श्रीमहाका महालक्ष्मीमहासरस्वतीस्वरूपिणी महा जगदम्भाभद्रकाली पराम्भायै नमः